दशकं 4 अष्टाङ्गयोगं सिद्धिं कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधियोगचर्यया पुष्टया सुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतातिवीर्यमैर् आप्लवादिनियमै च पाविता कूर्महे दृढममी सुखासनम् पङ्कजाद्यमपि वा भवत्परां तारमन्तरनुचिन्त्य सन्ततं प्राणयावमभियम्य निर्मला इन्द्रियाणि विषया तदापहृत् अस्महे भवतुपासनोन्मुखा अस्फुटेव पुषुते प्रयत्नतो धारये मदिशना मुहुर्मुहुः तेन भक्तिरसमन्तराद्रताम् उद्महेव भवदङ्घ्रिचिन्तका वस्फुटावयवभेदसुन्दरम् तत्त्वपूसुचिरशीलनावसात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता सतदाश्रया ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयितेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायका आश्रिता पुनरता पर्युच्यतौ आरवे महि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवा मुक्तभक्तकुलमौलितां गता संजरेम सुखनारदादिवत् त्वत्समाधिविजये तु या पुनः मंशुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयै उन्नयत्तज सुषमनयासनै लिङ्गदेहमपि सन्तजन्नदो लीयते त्वयि व्यापरे निराग्रह ऊर्ध्वलोककुतुकीतुमूर्धता सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवां ध्रुवपदान्तमीयते आस्थितोदयमहरालये यदा शेषवक्त्रदहनोष्मणाद्रते ईयते भवतुपाश्रयास्तदा वेदसा पदं मता स्वपुरैव वा तत्र वा तव पदेदवावसन् प्राकृता प्रलययेति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्ध जगदं दमोजसा तस्य चाक्षितिपयो महोनिला दोमहत्प्रकृतिसप्तकावृती तत्ततात्मगदया विसंसुखी याति ते पदम् अनावृतं विभो अर्चिरादिगतमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयाम् उच्चरन्तमनिलेश पाहि मां नारायणाखिल गुरो भगवन् नमस्ते सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।